हरि ओं नमः सर्वेभ्यः। यथा वयं शत्रुप्रत्ययं पठितवन्तः गतदृश्ये, तद्वत् एव अस्मिन् दृश्ये शानच् प्रत्ययं वयं पठामः। अत्र शानच् प्रत्ययः कुत्र भवति तथा शानच् प्रत्ययस्य कः अर्थः, शानच् प्रत्ययान्तरूपाणि कथं भवन्ति, तद्वत् एव शानच् प्रत्ययस्य प्रयोगः इत्युक्ते शानच् प्रत्ययान्तप्रयोगः कुत्र करणीयः अथवा कथं करणीयः इत्येतत् सर्वम् अस्मिन् दृश्ये वयं पश्यामः। यदि भवन्तः शत्रुप्रत्ययदृश्यं न दृष्टवन्तः, कृपया तद् दृष्ट्वा अत्र आगच्छन्तु। यतः अत्र आवश्यकाः अनेके विषयाः तत्रैव चर्चिताः इति कारणेन तस्य आवश्यकता अत्र अस्ति। यदि भवन्तः इतोपि न दृष्टवन्तः, कृपया शत्रुप्रत्ययं पठित्वा पुनः अत्र आगच्छन्तु। यदि लिङ्क्स् सर्वम् अत्र वीडियो डिस्क्रिप्षन् मध्ये अस्ति, तत्र तेन साहाय्येन भवन्तः द्रष्टुं शक्नुवन्ति। इदानीम् अत्र दृश्ये प्रविशामः। अत्र शानच् प्रत्ययः, यथा शत्रुप्रत्ययः वर्तमानकालार्थे कर्तृर्थे शत्रुप्रत्ययः आसीत्, तद्वत् एव शानच् प्रत्ययः अपि कर्तृर्थे वर्तमानकालार्थे च शानच् प्रत्ययः भवति। अस्तु, इदानीं तर्हि उभयोः अपि समानता दृश्यते चेत् कुत्र शत्रुप्रत्ययः प्रयोक्तव्यः, कुत्र शानच् प्रत्ययः प्रयोक्तव्यः इति चेत्, अत्र शत्रुप्रत्ययपठनवेलायाम् अस्माभिः दृष्टं यत् शत्रुप्रत्ययः सर्वदा परस्मैपदिभ्यः धातुभ्यः एव शत्रुप्रत्ययः भवति इति। परन्तु शानच् प्रत्ययः आत्मनेपदिभ्यः धातुभ्यः एव शानच् प्रत्ययः भवति। अत्र एकं स्मर्तव्यं, यदि अहं परस्मैपदी धातुः आत्मनेपदी धातुः इत्येवं वदामि, तर्हि उभयपदिनां धातूनां का गतिः इति पृच्छामः चेत्, अत्र उभयपदिनां धातूनां परस्मैपदिरूपाणि अपि भवन्ति, आत्मनेपदिरूपाणि अपि भवन्ति। यत्र परस्मैपदत्वेन प्रयोक्तुम् इच्छामः तत्र शत्रुप्रत्ययः युज्यते, यत्र आत्मनेपदत्वेन प्रयोक्तुम् इच्छामः तत्र शानच् प्रत्ययः युज्यते। अतः शत्रुप्रत्ययः परस्मैपदिभ्यः धातुभ्यः तथा उभयपदिभ्यः धातुभ्यः च शत्रुप्रत्ययः भवति। शानच् प्रत्ययः आत्मनेपदिभ्यः धातुभ्यः तथा उभयपदिभ्यः धातुभ्यः च शानच् प्रत्ययः भवति। अत्र किं ज्ञायते, अत्र उभयपदिभ्यः धातुभ्यः उभौ अपि प्रत्ययो तत्र भवितुम् अर्हतः इति। अस्तु, इदानीं शानच् प्रत्ययः कुत्र भवति, तस्य अर्थः कः इत्येवं वयं दृष्टवन्तः। इदानीं स्थूलतया एकवारं शानच् प्रत्ययान्तरूपनिर्माणं कथं भवति इति वयं पश्यामः। यथा शत्रुप्रत्ययस्य दृष्टवन्तः, तद्वत् एव अत्र शानच् प्रत्ययस्य अपि एकवारं पश्यामः। अत्र शानच् प्रत्ययः अत्र आत्मनेपदिभ्यः धातुभ्यः भवति इति कारणेन एकवारम् आत्मनेपदी धातुरूपाणि लकाररूपाणि लट्लकाररूपाणि यदि वयं सम्यक् जानीमः, शानच् प्रत्ययान्तरूपसिद्धिः सरला भवति। अत्र वदि अथवा वन्द् इति धातुः वर्तते। अत्र लट्लकाररूपाणि वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे इत्येवम्। एवं 9 आत्मनेपदरूपाणि सन्ति। तद्वत् एव अत्र पच् इति उभयपदी धातुं स्वीकुर्मः चेत् तत्रापि आत्मनेपदरूपाणि पचते, पचेते, पचन्ते इत्येवं 9 रूपाणि तत्र भवन्ति। इदानीम् अत्र वन्दते इति स्वीकुर्मः। अत्र वन्द् धातोः 9 रूपाणि वयं यदि जानीमः, ततः परम् अत्र प्रथमपुरुष एकवचनरूपं वयं चिनुमः। वयं प्रथमपुरुष एकवचनान्तं रूपं स्वीकृत्य तत्र ते इति सर्वदा भवति। आत्मनेपदरूपम् इति कारणेन तत्र सर्वत्र ते इत्येव भवति सामान्यतया। अत्र ते इति तिङ् प्रत्ययः वर्तते। ततः पूर्वं तत्र अङ्गं भवति, अत्र वन्द इति अङ्गं, ततः परं ते इति तिङ् प्रत्ययः। अतः ते इत्यस्य अपनयनं कृत्वा अवशिष्टः भागः इत्युक्ते अङ्गं किं भवति, वन्द इति अङ्गं भवति। अत्र किं नाम अङ्गम्, एतत् सर्वं वयं शत्रुप्रत्ययदृश्ये वयं दृष्टवन्तः। इदानीं वन्द इति अङ्गं भवति। वन्द अङ्गात् तत्र मान
इत्यनेन योजनेन तत्र वन्दमान इति प्रातिपदिकस्य सिद्धिः भवति। अत्रापि शानच् प्रत्ययः 3 लिङ्गेषु भवति। अतः प्रातिपदिकं पुंलिङ्गे वन्दमान इति प्रातिपदिकं, स्त्रीलिङ्गे वन्दमाना इति प्रातिपदिकं, नपुंसकलिङ्गे वन्दमानम् इति वन्दमान इति अकारान्तं प्रातिपदिकं। पुनः तत्र प्रथमाविभक्ति एकवचने रूपाणि एतादृशानि भवन्ति: वन्दमानः, वन्दमाना, वन्दमानम्। उदाहरणं वन्दमानः बालकः, वन्दमाना बालिका, वन्दमानं मित्रम् इत्येवं रूपाणि भवन्ति। पुनः तत्र विभक्तिरूपाणि कथं भवन्ति? अत्र यथा शत्रुप्रत्ययान्त विभक्तिरूपाणि भवन्ति तद्वतेव अत्रापि शानच् प्रत्ययान्त विभक्तिरूपाणि अपि भवन्ति। पुंलिङ्गे रामशब्दवत् रूपाणि भवन्ति: वन्दमानः, वन्दमानौ, वन्दमानाः इत्येवं 21 रूपाणि भवन्ति। स्त्रीलिङ्गे सीताशब्दवत् वा लताशब्दवत् वा रूपाणि भवन्ति: वन्दमाना, वन्दमाने, वन्दमानाः इत्येवं। नपुंसकलिङ्गे वनशब्दवत् वा जलशब्दवत् वा रूपाणि भवन्ति: यथा वन्दमानं, वन्दमाने, वन्दमानानि इत्येवम्। इदानीं रूपाणि वयं सम्यक् ज्ञातवन्तः। तत्र कथं तत्र रूपप्रातिपदिकसिद्धिः भवति इत्यपि वयं दृष्टवन्तः। इदानीं प्रक्रिया एतादृशी भवति। अत्र वन्द इति अङ्गं, तस्मात् शानच् इति प्रत्ययः भवति। अत्र शकारः, आकारः, नकारः, चकारः एवं वर्णचतुष्टयं वर्तते। तत्र शकारचकारयोः लोपः भवति, अतः आण इति अवशिष्यते। अत्र पुनः वन्द प्लस् आण इत्यस्यां स्थितौ तत्र यदि अङ्गस्य अन्तिमवर्णः अकारः भवति तर्हि मकारः मध्ये भवति। अतः वन्द मकार आण इत्यस्यां स्थितौ वन्दमान इति शब्दनिष्पत्तिः भवति। यदि अकारः न भवति तर्हि तत्र मकारः न भवति। यदि वा अदन्तम् अङ्गं भवति चेत् तर्हि मकारः भवति, अनदन्तम् अङ्गं भवति चेत् मकारः न भवति इति ज्ञातव्यम्। इदानीम् अत्र शानच् प्रत्ययविषयं किञ्चित् ज्ञास्यामः। अत्र अयं प्रत्ययः आत्मनेपदिभ्यः धातुभ्यः एव भवति। अत्र आत्मनेपदिभ्यः धातुभ्यः इति चेत् तत्र आत्मनेपदिनां धातूनां तथा उभयपदिनां धातूनामपि अयं प्रत्ययः भवति इति ज्ञातव्यं। तद्वतेव अनेन प्रत्ययेन प्रातिपदिकसिद्धिः भवति इत्यपि ज्ञातव्यं। यतः अत्र वन्दमान इति प्रातिपदिकं भवति, अतः प्रातिपदिकसिद्धिः अनेन प्रत्ययेन भवति इति ज्ञातव्यं। प्रायशः भवद्भिः पृष्टं स्यात् यत् पूर्वस्मिन् दृश्ये अत्र नामपदम् इति लिखितम् आसीत् शत्रुप्रत्ययदृश्ये, परन्तु अत्र प्रातिपदिकम् इति लिखितम् अस्ति इति। तत्र भेदः अस्ति वा इति? तत्र भेदः नास्ति। तत्रापि शत्रुप्रत्यये अपि प्रातिपदिकनिर्माणमेव भवति, शानच् प्रत्यये अपि प्रातिपदिकनिर्माणमेव भवति, परन्तु प्रातिपदिकात् नामपदं निर्मीयते। अतः नामपदम् इति साक्षात् अहं तत्र लिखितवान्। अत्र अहं स्पष्टार्थं प्रातिपदिकम् अहं लिखितवान्, परन्तु अत्रापि प्रातिपदिकात् नामपदं निर्माय नामपदस्य पुनः तस्य प्रयोगः क्रियते अग्रे। अतः अत्रापि शत्रुवत् एव प्रातिपदिकनिर्माणं भवति, तस्मात् पुनः नामपदनिर्माणं भवति। पुनः अत्र अर्थः कः भवति? वर्तमानकाले लट्लकारार्थे अयं प्रत्ययः भवति इति ज्ञातव्यं। तद्वतेव शत्रुप्रत्ययः कर्त्रार्थे शत्रुप्रत्ययः भवति, परन्तु अत्र शानच् प्रत्ययः तत्र 3 अर्थाः भवितुम् अर्हन्ति। यथा कर्त्रार्थे वा, नो चेत् कर्मार्थे वा, नो चेत् भावार्थे वा शानच् प्रत्ययः भवितुम् अर्हति। किमर्थम् इति चेत् अत्र आत्मनेपदरूपाणि भवन्ति चेत् शानच् प्रत्ययः तत्र भवितुम् अर्हति इति वयं दृष्टवन्तः। अत्र आत्मनेपदी रूपाणि कुत्र कुत्र भवन्ति? साक्षात् कर्तृप्रयोगे, यत्र धातुः वस्तुतः धातुः यदि आत्मनेपदी भवति तर्हि तत्र आत्मनेपदरूपाणि भवन्ति। यथा वन्दते, वन्देते, वन्दन्ते इत्यत्र वन्द प्लस् मान इत्यनेन वन्दमान इत्येतत् प्रातिपदिकं यदस्ति तत्तु कर्त्रार्थे भवति। किमर्थं? बालकः वन्दते, रामः वन्दते, बालिका वन्दते एवं कर्तृप्रयोगे वन्दते इति अस्ति, तस्मात् तत्र शानच् प्रत्ययः भवति। अतः वन्दमान इति शब्दः निष्पद्यते। अतः अयं शब्दः कर्त्रार्थे भवति। अतः बालकः वन्दमानः,
सीता वन्दमाना, बालिका वन्दमाना एवं प्रयोगः भवति। तद्वतेव एतादृश आत्मनेपदरूपाणि कर्मणि प्रयोगे अपि दृश्यन्ते। यथा बालकः पाठं पठति इति कर्तरिप्रयोगः, बालकेन पाठः पठ्यते, अत्र पठ्यते इत्येतद् कर्मणि प्रयोगे वर्तते। अत्रापि पुनः नवरूपाणि भवन्ति, पठ्यते, पठ्येते, पठ्यन्ते। एतद् भवन्तः पूर्वमेव जानन्ति इति अहं चिन्तयामि। अतः पठ्यते इत्येतदपि आत्मनेपदरूपम्, अतः तत्रापि शानच् प्रत्ययः भवितुम् अर्हति। अतः पठ्य प्लस् मान, पठ्यमानम्, अतः पठ्यमानं पुस्तकं, द बुक् विच् इस् बीइङ्ग् रेड् आर् विच् इस् रेड्, पठ्यमानं पुस्तकम्, एतादृशपदनिर्माणं कर्तुं शक्यते। तत्र पठ्यमान इति शब्देन तत्र कर्मार्थः ज्ञायते, अतः तत्र कर्मबोधः भवति। अत्र वन्दमानः इत्यत्र कर्तृबोधः भवति, पठ्यमान इत्यत्र कर्मबोधः भवति। तद्वतेव एतादृशरूपमेव तत्र भावे प्रयोगे अपि भवति। उदाहरणं बालकः हसति, बालकेन हस्यते, पुनः हस्यते इत्येतदपि आत्मनेपदरूपम् अस्ति। पुनः तत्रापि शानच् प्रत्ययः भवितुम् अर्हति। अतः हस्य प्लस् मान, हस्यमानम् इति रूपं, बालकेन हस्यमानम् इति चेत् इट् इस् लाफ्ड् बै द बाय्, तत्रापि शानच् प्रत्ययः भवति। कस्मिन् अर्थे? भावार्थे शानच् प्रत्ययः भवति। अतः कुत्र शानच् प्रत्ययः भवति तदनुगुणं तत्र कर्तृर्थे वा कर्मार्थे वा भावार्थे वा शानच् प्रत्ययः भवति इत्येतत् अस्माभिः ज्ञातव्यम्। ततः परम् अत्र कानिचन उदाहरणानि पश्यामः। यथा शत्रुप्रत्ययस्य उदाहरणं दृष्टवन्तः, तद्वत् एव अत्रापि उदाहरणानि भवन्ति। अत्र विशेष उदाहरणानि कान्यपि न सन्ति, एकवारं पश्यामः। वृक्षः वर्धमानः, बालिका ईक्षमाणा। वृक्षः वर्धमानः इति चेत् वृक्षः वर्धते इत्येवम् तत्र अर्थः गम्यते। So there is no present continuous, there is no present tense, both are same in this language. So वृक्षः वर्धमानः तथा वृक्षः वर्धते, उभयोः अपि समानः अर्थः। तद्वतेव बालिका ईक्षते, बालिका ईक्षमाणा इत्यत्रापि उभयोः अपि समानः एव अर्थः वर्तते। एतत् स्पष्टतया अस्माभिः अवगन्तव्यम्। इदानीं यदि एतत् स्पष्टम् अवगतवन्तः भवन्तः, इदानीम् अग्रे कानिचन अन्यानि अपि उदाहरणवाक्यानि वयं पश्यामः। बालः कम्पमानः सिंहं दृष्टवान्। बालः कम्पते, सः सिंहं दृष्टवान्। यः बालः कम्पते सः सिंहं दृष्टवान्, अथवा यः बालः कम्पते स्म सः सिंहं दृष्टवान्। एवम् उभयतः अपि अर्थः भवितुम् अर्हति। The boy who is trembling or who is shivering seen the lion. तद्वतेव तत्र वन्दमानः भक्तः एव श्रीधरः। So the one who is worshipping there is Sridhar. So सः तत्र वन्दमानः भक्तः एव श्रीधरः। तद्वतेव लम्बमानं फलं बालिका गृहीतवती। बालिका फलं गृहीतवती। कीदृशं फलं? लम्बमानं फलं लम्बते स्म, तत् फलं बालिका गृहीतवती। The balika took the whole hanging fruit. And tadvateva badhamana shirovedana shighram na nirgacchati. The headache does not subside. The troubling headache or which is troubling headache does not subside faster. And आतपे प्रतीक्षमाणेभ्यः मित्रेभ्यः पानकं रोचते। मित्रेभ्यः पानकं रोचते। The friends like the drink. And आतपे प्रतीक्षमाणेभ्यः मित्रेभ्यः, the friends who are waiting in the sunlight, they like the drink. So आतपे प्रतीक्षमाणेभ्यः मित्रेभ्यः पानकं रोचते। So एतानि कानिचन उदाहरणानि। इदानीं वयम् अग्रे चरामः। अहं वेगेन गच्छामि, यतः भवन्तः इदानीं शत्रुप्रत्ययं बहु सम्यक् जानन्ति, अतः तादृशानि एव वाक्यानि अत्रापि रचयितुं शक्नुवन्ति इति कारणेन अत्र कानिचन एव उदाहरणानि मया अत्र दीयन्ते। यदि भवन्तः अधिकानि उदाहरणानि इच्छन्ति, कृपया कमेण्ट् सेक्षन् मध्ये पृच्छन्तु। यदि कमेण्ट् सेक्षन् मध्ये भवन्तः अपि वाक्यनिर्माणं कृत्वा तत्र प्रेषयन्तु। यदि मम समयः भवति अहं तस्य परिशीलनमपि करिष्यामि। अस्तु, इदानीम् अग्रे गच्छामः। अत्र शानच् प्रत्ययः इति
इत्यत्र वयं रूपनिर्माणं कथं भवति इति वयं दृष्टवन्तः। परन्तु अत्र शत्रुप्रत्ययं यदा वयं पठितवन्तः तत्र क्लिष्टरूपाणि अपि सन्ति। इत्युक्ते क्लिष्टरूपाणि इति न, विशेषरूपाणि अपि कानिचन सन्ति यत्र विशेषधातवः भवन्ति, अणदन्त अङ्गधातवः यत्र भवन्ति तेषां विशेषशत्रुप्रत्ययान्तरूपाणि भवन्ति इति वयं दृष्टवन्तः। तद्वत् एव शानच् प्रत्यये अपि केषाञ्चन धातूनां विशेषरूपाणि भवन्ति। केषां धातूनां भवन्ति अथवा कथम् अथवा केषां धातूनां भवन्ति अथवा कुत्र विशेषरूपं भवति इत्येतद् वयम् अत्रापि ज्ञास्यामः। यथा शत्रुप्रत्ययपठने वयं धातूनां विभागं कृत्वा यथा वयम् अधीतवन्तः तद्वत् एव अत्र शानच् प्रत्ययाध्ययने अपि तद्वत् एव धातूनां विभागं कृत्वा अत्रापि रूपसिद्धिं ज्ञास्यामः। अत्र शत्रुप्रत्यये स्थूलतया तत्र विभागत्रयं कृतम् अस्माभिः। अत्र शानच् प्रत्यये विभागद्वयं क्रियते अस्माभिः। अत्र वन्दते इति एकः विभागः, तत्र पुनः अन्यस्मिन् विभागे कुरुते इति अयं धातुः अथवा अयं शब्दः तत्र वर्तते। अत्र वन्दति धातुः, तत्र वन्दते वन्देते वन्दन्ते इत्येतानि रूपाणि भवन्ति। अत्र येषां धातूनां अदन्तम् अङ्गं भवति ते धातवः अत्र प्रथमे विभागे भवन्ति। The dhatus which have the akaranta angams like vanda, which has hrasva akara at the end, such angams, if it has such dhatus, are placed in the first category, that belongs to first top category. So yesham dhatunam anadantam angam drishyate te dhatavaha dvitiye vibhage bhavanti. So the dhatus which do not have rasva akara at the end of the angam, they belong to the second category here. So only two categories. In the previous one we have seen the same adantanga category and anadantanga category, and we have also seen the dadati category where nakara does not present in the bahuvachanam. But such a case is not here. Here only there are two categories. First category with adanta category and second category is anadanta category. It's a very simple one here. So idanim katham रूपसिद्धिः भवति इति एकवारं पश्यामः। अत्र वन्दते इति प्रथमविभागं स्वीकुर्मः। तत्र वन्दमान एतद् वयं दृष्टवन्तः। पुंलिङ्गे वन्दमानः वन्दमानौ वन्दमानाः वन्दमानं वन्दमानौ वन्दमानान्। तत्र वन्दमान इति प्रातिपदिकं रामशब्दवत् रूपाणि भवन्ति एवं दृष्टवन्तः। स्त्रीलिङ्गे कथं भवन्ति रूपाणि? वन्दमाना इति स्त्रीलिङ्गप्रातिपदिकं सीताशब्दवत् वा लताशब्दवत् वा रूपाणि भवन्ति। तत्र वन्दमाना वन्दमाने वन्दमानाः वन्दमानां वन्दमाने वन्दमानाः एवं रूपाणि भवन्ति। तद्वत् एव नपुंसकलिङ्गे वन्दमान इति अकारान्तं प्रातिपदिकम्। अत्र पुंलिङ्गे अकारान्तं प्रातिपदिकं, स्त्रीलिङ्गे आकारान्तं प्रातिपदिकं, नपुंसकलिङ्गे अकारान्तं प्रातिपदिकम्। अत्र जलशब्दवत् वा वनशब्दवत् वा रूपाणि भवन्ति। जलं जले जलानि, वनं वने वनानि इत्येवं तत्र रूपाणि भवन्ति। तानि रूपाणि सरलानि इति कारणेन अहम् अग्रे गच्छामि। इदानीं द्वितीयं विभागं पश्यामः। तत्र पश्यामः चेत् कुरुते, तत्र कुरुते इत्यत्र ते इति इत्यस्मात् प्रत्ययात् पूर्वं यदङ्गम् अस्ति तदङ्गम् आनदन्तम् अङ्गं वर्तते। यतः तत्र उकारः अन्ते अस्ति, अकारः ह्रस्वः अकारः तत्र नास्ति, अतः अनदन्तम् अङ्गं वर्तते। यत्र अनदन्तम् अङ्गं वर्तते, यत्र इदानीम् अदन्तम् अङ्गं वर्तते चेत् वन्दते इत्यत्र प्रथमपुरुष एकवचनान्तं रूपं स्वीकृतवन्तः। वन्दते वन्देते वन्दन्ते इत्यत्र वन्दते इति प्रथमपुरुष एकवचनान्तं रूपं स्वीकृत्य तत्र मान इति योजयितवन्तः वयं। परन्तु कुरुते इत्यत्र रूपाणि कथं भवन्ति? कुरुते कुर्वाते कुर्वते, तत्र द्विवचनान्तं रूपम् अस्माभिः स्वीकरणीयं। कुर्वाते इत्येतद् रूपं। पुनः तत्र यत्र अनदन्तम् अङ्गं भवन्ति तत्र मकारः न भवति, अतः मकारः प्लस् मान इति प्रथमवर्गस्य भवति, प्रथमविभागस्य भवति। अत्र द्वितीयविभागे मकारः न भवति, केवलम् आन इत्येव भवति। अतः कुर्वाते इत्यत्र ते इत्यस्य अपनयने कुर्वा प्लस् आन कुर्वाण इति रूपं भवति। अतः पुंलिङ्गे कुर्वाण इति अकारान्तं प्रातिपदिकं, स्त्रीलिङ्गे कुर्वाणा इति
आकारान्तं प्रातिपदिकं, नपुंसकलिङ्गे कुर्वाण इति पुनः आकारान्तं प्रातिपदिकं। पुनः रामशब्दवत्, सीताशब्दवत्, वनशब्दवत् रूपाणि भवन्ति। कुर्वाणः, कुर्वाणौ, कुर्वाणाः, कुर्वाणं, कुर्वाणौ, कुर्वाणान्। पुनः कुर्वाणा, कुर्वाणे, कुर्वाणाः, कुर्वाणां, कुर्वाणे, कुर्वाणाः। पुनः कुर्वाणं, कुर्वाणे, कुर्वाणानि, कुर्वाणं, कुर्वाणे, कुर्वाणानि। एवं रूपाणि भवन्ति। अत्र एकं स्मर्तव्यं, यत्र अत्र आन प्रत्ययः भवति चेत् तत्र नकारः वर्तते, अतः तत्र नत्वं भवति वा इति एकवारं द्रष्टव्यं। यदि भवन्तः नत्वं कथं भवति इति न जानन्ति, अत्र नत्वं नाम कः नकारः, अत्र वन्दमानः इत्यत्र दन्त्यनकारः वर्तते, अत्र कुर्वाणः इत्यत्र मूर्धन्यः नकारः वर्तते। तर्हि कः नकारः तत्र भवति इति प्रश्ने कृते तत्र नत्वम् इति किञ्चित् कार्यं वर्तते। यत्र यत्र रेपशकाराभ्यां तत्र नकारस्य नत्वं भवति इति वयं दृष्टवन्तः। यदि नत्वनियमान् भवन्तः न जानन्ति, अत्र अस्य दृश्यस्य अधः एव नत्वदृश्यस्यापि लिङ्क् दत्तं वर्तते, एकवारं तद् दृष्ट्वा तदपि पठित्वा अत्र आगच्छन्तु। अतः एकवारम् अत्र चिन्तनीयं, यत्र नकारः भवति यत्र नकारः भवति इत्येवं दृष्ट्वा तत्र तदनुगुणं तत्र रूपरचना करणीया। अतः कुर्वाण इत्यत्र नकारः नत्वं भवति। तावदेव अत्र विभागद्वयमेव, प्रथमे विभागे मान इति भवति, द्वितीयविभागे आण इति भवति प्रथमं। द्वितीयं तु प्रथमविभागे प्रथमपुरुष एकवचनान्तं रूपं स्वीकुर्मः, द्वितीयविभागे प्रथमपुरुष द्विवचनान्तं रूपं स्वीकुर्मः। अतः कुर्वाण इति रूपसिद्धिः भवति। इदानीम् एतादृशानि कानिचन उदाहरण धातून् वयं पश्यामः। अत्र प्रथमविभागे अत्र केचन धातवः सन्ति। अत्र वन्दते इतर वन्दमान, वर्धते वर्धमान, एधते एधमान, कंपते कंपमान, भाषते भाषमान, पचते पचमान, ईक्षते ईक्षमान। पुनः अत्र पच् इति धातुः उभयपदी धातुः, अतः तत्र पचते पचमान इति शानच् प्रत्यये अपि शानच् प्रत्यययोजनेन पचमान इति रूपसिद्धिः, शत्रुप्रत्यययोजने तत्र पचन् अथवा पचत् इति रूपसिद्धिः भवति। पुनः इदानीं द्वितीयविभागस्य केचन धातवः अत्र सन्ति। कुरुते कुरुते कुर्वाते कुर्वते, अत्र कुर्वाते कुर्वाणः। क्रीणीते क्रीणीते क्रीणाते क्रीणते, क्रीणाते पुनः क्रीणानः। पुनः अधीते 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 अधीयाते अधीयते, पुनः अधीयाते इति एतत् द्विवचनान्तरूपं, पुनः अधीयान अधीयानः। पुनः ब्रूते ब्रुवाते ब्रुवते, ब्रूते ब्रुवाते ब्रुवते, अत्र ब्रुवाते इति द्विवचनान्तं रूपं, ब्रुवाते ब्रुवाणः। पुनः जानीते जानाते जानते, पुनः जानाते इति द्विवचनान्तं रूपं, पुनः जानानः। पुनः भुङ्क्ते भुञ्जाते भुञ्जते, अत्र भुञ्जाते इति द्विवचनान्तं रूपं, भुञ्जानः इति शानच् प्रत्ययान्तरूपं। पुनः शेते शय्याते शेरते, पुनः तत्र शय्याते इति द्विवचनान्तं रूपं, शय्यानः इति रूपं तत्र। अतः कुरुते कुर्वाणः, क्रीणीते क्रीणानः, अधीते अधीयानः, ब्रूते ब्रुवाणः, जानीते जानानः, भुङ्क्ते भुञ्जानः, शेते शयानः, वन्दते वन्दमानः, वर्धते वर्धमानः, एधते एधमानः, कंपते कंपमानः, भाषते भाषमानः, पचते पचमानः, ईक्षते ईक्षमाणः। एवं तत्र शानच् प्रत्ययान्त रूपाणि भवन्ति। इदानीम् अग्रे कानिचन उदाहरणानि अत्र विशिष्टप्रयोगान् पश्यामः। तद्वत् एव अत्र विशिष्टरूपाणामपि प्रयोगम् एकवारं पश्यामः। कार्यं कुर्वाणाः कर्मकर्यः अधिकं धनम् इष्टवत्यः। स कर्मकर्यः अधिकं धनम् इष्टवत्यः। द फीमेल वर्कर्स आस्क फॉर मोर मनी आर दे लाइक मोर मनी। ताः किं कुर्वन्ति? कार्यं कुर्वन्ति। अतः कार्यं कुर्वाणाः ताः कर्मकर्यः अधिकं धनम् इष्टवत्यः। तद्वदेव शयानाः वृद्धाः प्रातः उष्णपानीयम् इच्छन्ति। वृद्धाः
the old men, pratah ushnapaniyam ichanti, the hot drink, they'll expect or they ask for hot drink. Kim kurvanti te shayanaah santi itukte sherate te sherate अतः शयानाः वृद्धाः प्रातः उष्णपानीयम् इच्छन्ति. पुनः भुञ्जानाः भगिन्यः मधुरं न स्वीकुर्वन्ति. भगिन्यः मधुरं न स्वीकुर्वन्ति. The sisters do not take the sweet. And भुञ्जानाः, the eating sisters, the sisters who are eating at present, they don't take the sweet. And adhiyaneshu chatreshu shraddha bhavet. The shraddha should be there in the students. And who are those students? Adhiyaneshu, the studying students or reading or learning students should have shraddha. And vikrinanabhyah shiksharthinibhyah pustakam svikarotu. So from the female students take the book. Who are those? The female students who are selling. From them you take the book. Tadvateva balaha bruvanaha shyate. So the boy sleeps and tells something. He is telling and sleeping something. He is doing both the actions at the same time. Idanim kanichana अन्ये प्रयोगाः अपि सन्ति. त्वया पठ्यमानं पुस्तकं ददातु. Give me the book that is read by you or that is being read by you. Both are same. पुनः अर्जुनेन प्रार्थ्यमानेन कृष्णेन विश्वरूपं दर्शितं. कृष्णेन विश्वरूपं दर्शितं. कृष्णः विश्वरूपं दर्शितवान्. So Krishna showed Vishwarupa was shown by Krishna, who is requested by Arjuna. So Arjuna Krishnam prarthayate. Krishna Vishwarupam darshitavan. Tatra prarthayate iti na prarthayata iti bhavati. अतः भूतकाले अर्जुनेन प्रार्थ्यमानेन कृष्णेन विश्वरूपं दर्शितं. पुनः मित्रेण हस्यमानाया क्षम्यतां मित्रेण हस्यमानाय कुप्यते बालकः. अत्र मित्रं हसति, मित्रेण हस्यते, पुनः हस्यते तस्मात् शाणच्प्रत्ययः. अतः हस्यमानं, मित्रेण हस्यमानं, बालकः कुप्यते. अत्र कुप्यते न कुप्यति इति भवति. अत्र बालकः कुप्यति. So boy gets anger because of the laugh of the friend. So मित्रेण हस्यमानाय कुप्यति बालकः. तद्वदेव हरिणा अधिशय्यमानं वैकुण्ठं नरः प्रविशति. अत्र नरः प्रविशति. कुत्र प्रविशति? वैकुण्ठं प्रविशति. So Nara enters, the man enters to the Vaikuntha. And कीदृशः वैकुण्ठः सः? हरिहि अधिशेते वैकुण्ठम्. अत्र विशेषः कः इति चेत् अत्र शी इति धातुः, शेते इति रूपम्. अत्र हरिहि वैकुण्ठे शेति. He sleeps in the Vaikuntha or he lies down in the Vaikuntha or resides in the Vaikuntha. अत्र अधिशेते. अत्र यत्र अधि इति उपसर्गपूर्वकः शी धातुः भवति तत्र अधिकरणस्य कर्मत्वं भवति. So there we will not use saptami, instead we use द्वितीया. अतः हरिः वैकुण्ठम् अधिशेते. अत्र हरिः वैकुण्ठे शेते, हरिः वैकुण्ठम् अधिशेते. इदानीं हरिः वैकुण्ठम् अधिशेते तस्य पुनः कर्मणि प्रयोगे हरिणा वैकुण्ठः अधिशय्यते इति रूपम्. हरिः हरिणा वैकुण्ठः अधिशय्यते इति रूपम्. पुनः अधिशय्यते तस्मात् शानच् प्रत्ययं कुर्मः चेत् हरिणा वैकुण्ठः अधिशय्यमानः इति रूपम्. पुनः नरः प्रविशति. कुत्र प्रविशति? वैकुण्ठं. तत्र द्वितीया. अतः अधिशय्यमानः इत्यत्र द्वितीया भवति. अतः हरिणा अधिशय्यमानं वैकुण्ठं नरः प्रविशति. So Nara enters into the Vaikuntham in which Hari resides. पुनः भवत्या लिख्यमानं पुस्तकं मया पिपठिष्यमानम्. अत्र भवती पुस्तकं लिखति. You write the book. So भवत्या लिख्यते पुस्तकं in the कर्मणि. You write. The book is written by you. The book is written by you. The भवत्या पुस्तकं लिख्यते. पुनः लिख्यते इत्यस्मात् शानच् प्रत्यये कृते लिख्यमानं. भवत्या
pustakam likhyamaanam. The book which is written by you. Maya pipatishyamaanam. Atra aham patitum ichchami iti prayogah. Aham patitum ichchami. I like to read. Aham pipatishami. Atra sananta prayogah. Atah pipatishami iti ekameva padam. Patitum ichchami ityasmin arthe pipatishami. Aham pipatishami. I like to read. Idanim कर्मणि प्रयोगे maya pipatishyate. It is liked by me to read. But maybe the translation looks little hard because we don't use such translations. But I try to do the literal translation, but you hope you follow it, what I meant. Aham pipatishyami. Maya pipatishyate. Brah pipatishyate tasmat shanachya krite. Pipatishyamaanam. Kim pipatishyamaanam pustakam. So maya pustakam pipatishyamaanam. Iti chet the book which is liked by me to read is the book which is written by you, or which is being written by you. So the book that you are writing right now, I like to read that book. That's what it actually means. So bhavatya likhyamaanam pustakam maya pipatishyamaanam asti. Astu agrimam vakyam dhirena bhuyamaanat shatruna palayamanam. अत्र धीरः भवति. भावे प्रयोगे धीरेण भूयते. पुनः भूयते इत्यस्मात् शानच् प्रत्यये कृते भूयमानं. धीरेण भूयमानं. शत्रुः पलायते. शत्रुः पलायते इति कर्तरिप्रयोगः. कर्मणि प्रयोगे शत्रुना पलायते इति भवति. पुनः तत्र शानचि कृते शत्रुना पलायमानम् इति भवति. अत्र धीरेण भूयमानात् शत्रुना पलायमानम् इति चेत् by the existence of, or with the existence of the veera, the enemy runs away. So that's what it actually means. So dhirena bhuyamanat shatruna palayamanam. Astu. Evam atra yani udaharanani dakshina parshve santi tani visishtani udaharanani santi. यदि एतानि अपि सम्यक् अवगच्छन्ति उत्तमम्. अत्र यदि न अवगम्यते किञ्चित् चिन्ता मास्तु. अत्र यदि भवन्तः वामपार्श्वे विद्यमानानि सम्यक् अवगच्छन्ति तानि एव पर्याप्तानि प्राथमिकानां. परन्तु यदि भवन्तः अग्रिमस्तरं गन्तुम् इच्छन्ति तदानीं कृपया दक्षिणपार्श्वे विद्यमानानामपि अवगमनं प्राप्तुं प्रयत्नं कुर्वन्तु. अस्तु, एवम् अद्यतनविषयः समाप्यते. अत्र यदि कोऽपि प्रश्नः अस्ति चेत् कृपया कमेण्ट्स् मध्ये प्रेषयितुं शक्नुवन्ति. तद्वदेव एतादृशानि विशिष्टवाक्यानि विशिष्टप्रयोगानि एकवारं लिखित्वा कमेण्ट्स् मध्ये प्रेषयन्तु. यदा समयः मम भवति अहं तेषां परिशीलनमपि करिष्यामि. होप् दिस् video is useful for all of you. And if you have any queries or if you want to interact with us, you can even join our forum, or you can also join our Telegram group. You can find the links for all of them in the description of this video. And subscribe to this channel Sanskrit.today to watch more videos like this, and share this with your friends and interested people or group. Astu, vayam samapayamah. Dhanyavadah.